दीपाराधन मुहूर्तस्व मुहूर्तमस्तु आगम्या ओम केशवाय स्वाहा ओम नारायणाय स्वाहा ओम माधवाय स्वाहा ओम केशवाय नमः ओम नारायणाय नमः ओम माधवाय नमः ओम गोविंदा विष्णु वसुदेवा वामन विक्रम ऋषिकेश पद्मनाभ दामोदर संग्रहणा वासुदेवा विद्युमना बुद्धा पुरुषोत्तमाधोक्षजा नारसिंहा जनार्दना उपेन्द्राय श्रीकृष्णाय नमः उत्तिष्ठन्तु भविष्याचाः एते भूनिवारकाः एते दानविरोधेन ब्रह्मकर्मसमारभे ॐ भुवः ॐ शुभः ॐ महाः ॐ जनः ॐ तपः ॐ सत्यं तत्सवितुरेण्यं मध्वो देवस्तुति मेघि नामसूर्यातोमा पूज्यो वीरसोमसंग्रं रामेश्वर परमेश्वरी चतुर्वाभ्यां सुरेश्वरने मोक्षे महाविष्णुराज्ञानोत्तमान्त्याक्षारूपे वैवस्वतमन्वन्तरे अस्मिन् वर्तमानव्यवहारिकशान्त्रवानेन विरोधिनामसंवत्सरे तन्वसाराधं दर्शयेन विष्णु अन्ते रुद्रसमाहितः मूले तत्र स्थितो ब्रह्म मध्ये मातृगणा हुता वृक्षौदा सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदो यजुर्वेदः सामवेदो अधर्मणः वेदान्तर्वे रसामुनिमादिकाः यज्ञेन्द्रेव गोदावसत्सरि नवसोदकेन पूजाद्रव्यानि प्रोक्ष्यादेवम् आत्मानं प्रोक्ष्य नवसोदकेन पूजाद्रव्यानि प्रोक्ष्य देवम् आत्मानं प्रोक्ष्य श्रीमाव्यासुपामेनायामि आवाहनोपयामि कथितसिंहासनोपयामि नवरत्नसिंहासनोपयामि पादयोः वाद्यन्नोपयामि हस्तयोः अध्ययनोपयामि मुखे आत्मनोपयामि नव्यानापोष्टामि भवस्तानुद्येदारः मेलनाय दीक्षते अवस्वतमोर्चः तस्य वादिकेनः पृथिवीरो मातरः तस्मारङ्गमापरोजे शिक्षया जन्मतः आपोजनितानहल्दीमावेन नमः शुद्धोदकस्नानोपयामि ॐ नमो भगवते रुद्राय ॐ नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः आपोष्टामि भोष्टामुद्यदानः महेरणाय शिक्षसे योगस्वतमोर्चः तस्य वादेन आवृत्तिरो मातरः तस्मारङ्गमानुभोजि शिक्षया जन्मतः आपोजनेतादिनः श्रीमाव्यासुत्पामे नमः अमृताभिषेकमस्तु घण्टाभिषेकमस्तु गानानां समृद्धात्मनोपयामि ज्येष्ठाय महावस्त्रमोपयामि वस्त्राहं पुष्पमोपयामि ओम विद्यापदेकं परमं पवित्रं प्रजापतेयस्सर्वं वस्त्राहं आयुष्यवल्लीकं बालमस्तुतेज श्रीमाव्यासुत्पामे नमः विद्यापदेकार्थं पुष्पमोपयामि यं तद्भारान्तरादिशं इष्टमुष्टाङ्गीश्वरीकं ईश्वरीकं सर्वभूतानां कामियोपयेत्यं देवाभ्यासुष्पामे नमः वीर्यश्री चन्द्रमोपयामि आयने देवरायणे दुर्वारोहं तुष्पिणीः अदाच्यवण्डलीकानि समुद्रञ्च गृहाणि देवाभ्यासुष्पामे नमः दुर्वाक्षतैः पुष्पैः कुङ्कुमपूजयामि महाशिखराय नमः वामदेवाय नमः विरूपाक्षाय नमः कपिद्दिने नमः नीललोहिताय नमः शङ्कराय नमः शूलपाणे नमः कट्वाङ्गिने नमः विष्णुवल्लभाय नमः श्रीविष्टाय नमः अंबिकानादाय नमः श्रीकण्ठाय नमः भक्तवत्सलाय नमः भवाय नमः सर्वाय नमः त्रिलोकेशाय नमः शिखण्ठाय नमः शिवप्रियाय नमः उग्राय नमः कपालाय नमः कामाराय नमः अन्धकासुरसूत्राय नमः गंगाधराय नमः ललाटाक्षाय नमः कालकालाय नमः कृपानिधेय नमः भीमाय नमः परशुहस्ताय नमः मृगपाणिने नमः जटाधराय नमः कैलासवासिने नमः कवचने नमः कठोराय नमः त्रिपुरान्तकाय नमः वृषाङ्काय नमः वृषभारूढाय नमः भस्मोद्भूतविग्रहाय नमः सामप्रियाय नमः सर्वमायाय नमः त्रिमूर्ताय नमः अनीश्वराय नमः सर्वज्ञाय नमः परमात्माय नमः सोमसूराग्निलोचनाय नमः हविष्णे नमः यज्ञे नमः सोमाय नमः पंचवक्त्राय नमः सदाशिवाय नमः विश्वेश्वराय नमः वीरभद्राय नमः गणनाथाय नमः प्रजापतये नमः हिरण्यरेतसाय नमः मुखाय नमः गिरिध्वनिने नमः गिरिप्रियाय नमः कृतवा परमधाधिपदाय नमः मृत्युञ्जयाय नमः सूक्ष्मतमे नमः जगत् वदाय नमः वनस्पतिर्भवैतिनानागन्धैः सुसंहितः आग्नेयः सर्वदेवानां ध्रुवोऽयं प्रतिगुह्यतां भीमाव्यासेन पुष्पामे नमः साक्षात् परिमलधूपमावाहयामि
नमोस्तुते शुद्ध आचरण प्रयामी नीराजन नीराजनानां पुष्पाभ्यं समर्पयामि नमस्करोमि उमाव्यासेश्वरस्वामिने नमः आनन्दकर्पूर नीराजनं समर्पयामि नीराजना देवं विश्वात्मं विश्वजम्भवं विश्वनारायणं देवमक्षरं विश्वदेवेदं जगमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणं परो ज्योतिरामनारायणं परः अनन्तमवियोगं समुद्रयन्तं विश्वजम्भवं पद्मभूषणं दीवारसोकवर्धनती वीतावासस्यनोपमा अस्यास्योक्षरपरमस्वराट् राजाधिराजाय प्रभैरसायिने नमो वयं वै श्रवणाय तमे कामाय वै श्रवणाय महाराजाय नमः ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ शुभायां विश्वमूर्तिषु त्वं यज्ञस्त्वं वशिष्ठास्त्वं इन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मस्त्वं प्रजापति तदा पूज्योति जन्मजदुःखविनाशितलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं देवमुनिप्रवराचितलिङ्गं नामदहनकरुणाकरलिङ्गं रावणदर्पविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं सर्वसुगन्धसुलेपितलिङ्गं बुद्धिविवर्धनकारणलिङ्गं सिद्धसुरासुरवन्दितलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं कनकमहामणिभूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गं धक्षसुयज्ञविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं कुङ्कुमचन्दनलेपितलिङ्गं कण्ठकहारशोभितलिङ्गं कञ्चितपापविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं देवगणार्चितसेवितलिङ्गं भावयकत्तिरिदेव च लिङ्गं
दिनकरकोटिजवासितलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् अष्टदलो परिवेष्टितलिङ्गं सर्वसमुद्रपकारणलिङ्गम् अष्टदरिद्रविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् सुरगुरुसुरवरपूजितलिङ्गं सुरवनपुष्पसुराशितलिङ्गं परमपदं परमात्मकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् लिङ्गाष्टकजनं पुण्यं यत्पठयत् शिवसन्निधौ शिवलोकमाप्नोति शिवेन समोदते त्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकोपुरादिनाथकालभैरवं भजे मళ్ళీ చెప్తారు అందరూ విలకేటి కదంబ వనవాటి సునాకపటలే కోటిరచారుధర కోటి మణి కిరణ కోటి తరంజిత పద పాటీరగంధ కుచసాటి కవిత్వ పరిపాటి మగాది పసుత కోటి కులాదధిక దాటి ముదార ముఖ వీటి రసేన తనుతాం ద్వైపాయన ప్రభుతి సేపాయుధా తృతివ సోపాన ధూళి చరణ పాపాపహస్వామనుజాపానులీన జనతా పాపనోద నిపుణా నీ పాలయాసురభిదూపాలు కాదు విదూపాదు దంచయతు మాం రూపాదికాశికర భూపాల వంశమణి దీపాయుత భగవతి హర హర మహాదేవ శంభో శంకర